नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। मायाकल्पित मात्रता मुखमृषाद्वैत प्रपंचाश्रयः सत्यज्ञान सुखात्मक श्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। अस्माभिः ज्ञाननिवर्त्यत्वान्यथानुपपत्तिप्रकरणम् अधीतम्। तत्र अन्ततो गत्वा एकः प्रश्नः आसीत्। तस्य प्रश्नस्य समाधानम् उक्त्वा अविद्यालक्षणम् अज्ञानलक्षणनिर्वचनम् इति एकं प्रकरणमस्ति। तत् प्रकरणम् अद्य आरभ्य द्रष्टव्यमस्ति। ह्यः अन्ते एकः प्रश्नः आसीत् यत् अज्ञानकल्पितत्वरूपं मिथ्यात्वं घटपटादिप्रपञ्चे स्यात्, तथापि अज्ञाने अज्ञानकल्पितत्वम् अस्ति न वा? ब्रह्मभिन्नस्य सर्वस्यापि मिथ्यात्वम् अद्वैतिना वक्तव्यं चेत् अज्ञानस्यापि मिथ्यात्वं वक्तव्यं। प्रकृते तु ज्ञाननिवर्त्यत्वान्यथानुपपत्त्या कीदृशं मिथ्यात्वं कल्प्यते? अज्ञानकल्पितत्वापरपर्यायं मिथ्यात्वं कल्प्यते इति सिद्धिकारैरुक्तम्। एतादृशं मिथ्यात्वं घटपटादौ भवितुम् अर्हति, अज्ञाने अज्ञानकल्पितत्वम् अस्ति न वा इति एकः प्रश्नः। तस्य एकेन वाक्येन उत्तरं वक्तव्यं चेत् अज्ञाने अपि अज्ञानकल्पितत्वम् अस्ति। तदर्थं प्राचीन आचार्याणां वचनानि बालबोधिनीकारैः उदाहृतानि सन्ति। अज्ञानस्य स्वपरनिर्वाहकत्वं वर्तते इति तेषां वाक्यं। संक्षेपशारीरकस्थं श्लोकम् एकं ते उदाहरन्ति। स्वाज्ञानमेव इदम् आत्मपर प्रक्लुप्तौ शक्तं भवेत् इति न किञ्चन दौस्थ्यमस्ति इति। अज्ञानं स्वस्य परस्य च कल्पकम् इति तस्य वाक्यस्य अर्थः। यथा उदाहरणं वक्तुं तैः अन्यः अपि श्लोकः उदाहृतः। भेदञ्च भेद्यञ्च भिनत्ति भेदः यथैव भेदान्तरमन्तरेण, मोहञ्च कार्यञ्च बिभर्ति मोहः तथैव मोहान्तरमन्तरेण इति एका कारिका उदाहृता अस्ति। सरलतया अस्याः कारिकायाः अर्थः वक्तव्यः चेत् इत्थं वक्तुं शक्यते। घटः पटो न इत्याकारकः कश्चित् भेदो वर्तते। घटः अस्य भेदस्य अनुयोगी, पटः अस्य भेदस्य प्रतियोगी। प्रतियोग्यनुयोगिनोः भेदं कर्तुं कश्चित् भेदः इति पदार्थो वर्तते। किन्तु भेदस्य अनुयोगिनः सकाशात् प्रतियोगिनः सकाशात् भेदः अस्ति न वा इत्युक्ते भेदः अस्ति। भेदः इति अन्यः पदार्थः, अनुयोगी अन्यः, प्रतियोगी अन्यः। प्रतियोगी अनुयोगिनोः भेदो वर्तते, किन्तु भेदस्य प्रतियोगिनः सकाशात् भेदो वर्तते न वा इत्युक्ते भेदो वर्तते, किन्तु सः अन्यः कश्चित् भेदः न स्वीकर्तव्यः अस्ति। तादृशस्थले
सः भेदः स्वपरनिर्वाहकः स्वस्यापि भेदं करोति परस्यापि भेदं करोति इति यथा स्वीक्रियते तद्वत् अज्ञानं स्वमपि कल्पयति परमपि कल्पयति इति स्वाज्ञानमेव इदम् आत्मपर प्रक्लृप्तौ शक्तं भवेत् इति अनेन वाक्येन उक्तम्। आत्मक्लृप्तौ इत्युक्ते स्वकल्पने, परक्लृप्तौ इत्युक्ते परस्य कल्पनेऽपि शक्तं भवेत्। अतः दौस्थ्यं किंचन अपि अत्र नास्ति इति पूर्वाचार्याणां मतम् अनुस्रियते चेत् अज्ञानस्य स्वपरनिर्वाहकत्वं वर्तते। तद् इति कृत्वा यथा अज्ञानकल्पितत्वं घटपटादौ आगच्छति तद्वत् स्वात्मनि अज्ञाने अपि अज्ञानकल्पितत्वं स्वीकर्तुं शक्यते। तर्हि अज्ञानकल्पितत्वरूपं मिथ्यात्वम् अज्ञाने अव्याप्तं भवेत् इति शङ्का नास्ति। विस्तरेण च अयमर्थः बालबोधिन्यां निरूपितः अस्ति। इतः परम् अथ अज्ञानवादे अज्ञानलक्षणनिरुक्तिः इति प्रकरणम्। आचार्य केचन प्रश्नाः चैट् बाक्स् मध्ये मया स्थापितम् एतत् सर्वे प्राक्तन अध्यायस्य सम्बद्धाः एव सन्ति। एवं कक्षायाः अन्ते पश्यामः। अज्ञानवादे अज्ञानलक्षणनिरुक्तिः इति वर्तते। अज्ञानपेटिका इति अस्य भागस्य नाम। अज्ञानम् अधिकृत्य बहूनि प्रकरणानि सन्ति। अज्ञानपेटिका इति तस्य तेषां प्रकरणानां सांप्रदायिकं नाम वर्तते। अज्ञानपेटिकां समाप्य अनिर्वचनीयवादः, अनिर्वचनीयपेटिका आरभ्यते। अन्ते च सत्तात्रैविध्य उपपत्तिः इति अन्तिमं प्रकरणं प्रथमपरिच्छेदस्य वर्तते। अस्माकं तत्र पाठ्यक्रमे अज्ञानलक्षणमात्रं वर्तते, अतः तदेव अस्माभिः प्राधान्येन पठनीयम्। अज्ञानवादे अज्ञानलक्षणनिरुक्तिः इति खलु तत्र शीर्षकं दत्तम्, अतः अज्ञानवादो नाम कः इति मया उक्तं। बहूनि प्रकरणानि अज्ञानम् अधिकृत्य, अज्ञानस्य विषयः कः, अज्ञानस्य आश्रयः कः, अज्ञानस्य भावरूपत्वे प्रत्यक्ष प्रमाणम्, अज्ञानस्य भावरूपत्वे अनुमानं, श्रुतयः, अर्थापत्तिः इति बहूनि प्रकरणानि सन्ति। तस्य सर्वस्यापि प्रकरणस्य मिलित्वा एकं नाम अज्ञानवादः, अज्ञानपेटिका इति च। तत्र प्रथमं प्रकरणम् अज्ञानलक्षणनिरुक्तिः इति वर्तते। अस्माभिः इदमेव प्रकरणं प्राधान्येन पठनीयम् अस्ति। तत्र पूर्वेण प्रकरणेन सह संगतिर्वक्तव्या, यतोहि इदं प्रकरणम् आरभ्यते अथ केयम् अविद्या इति। का सा अविद्या इति प्रश्नो वर्तते। अयं प्रश्नः प्रसंगात् उद्भावितो वर्तते, यतोहि पूर्वतनं प्रकरणम् एकजीववादनिरूपणार्थम् आसीत्। एकजीववादस्थापनं पूर्वस्मिन् प्रकरणे कृतम्। तत्र च निगमनवाक्यं कीदृशम् अस्ति इति भवन्तः पश्यन्तु। तस्मात् अविद्योपाधिकः जीवः एक एव इति सिद्धम् इति पूर्वतनस्य प्रकरणस्य निगमनवाक्यं वर्तते। तस्मात् अविद्योपाधिको जीवः एक एव इति सिद्धम्। तर्हि अत्र पूर्वपक्षिभिः प्रसंगो लब्धः। अविद्योपाधिको जीवः इति भवद्भिरुच्यते। का सा अविद्या इति कर्कशाशयः पूर्वपक्षी प्रश्नं करोति। अथ का इयम् अविद्या? अविद्योपाधिको जीवः, जीवस्य उपाधिः अविद्या इति त्वया उक्तं। का सा अविद्या? किं तस्याः स्वरूपं? किञ्च लक्षणम्? अविद्यायाः किं वृत्तित्वे अविद्या वर्तते इत्यत्र किं प्रमाणम् इति क्रमेण बहूनि प्रकरणानि सन्ति। आदौ तावत् का इयम् अविद्या इत्युक्ते अविद्यायाः लक्षणं किम् इति प्रश्नकर्तुः आशयो वर्तते। तत्र तावत् चित्सुखाचार्यैः यत् लक्षणं प्रणीतं तस्यैव लक्षणस्य उपरि दूषणाभिधानं पूर्वपक्षिणा प्रथमतः क्रियते। चित्सुखाचार्याणाम् अविद्यालक्षणं प्रसिद्धं,
श्लोकरूपेण तैः उपनिबद्धं वर्तते। अनादिभावरूपं यत् विज्ञानेन विलीयते तदज्ञानमिति प्राज्ञाः लक्षणं संप्रचक्षते। बालबोधिन्याम् अयं श्लोकः उदाहृतः, किन्तु तत्र मुद्रणदोषो जातः वर्तते। अनादिभावरूपं यत् विज्ञानेन विलीयते तदज्ञानमिति प्राज्ञाः लक्षणं संप्रचक्षते इति चित्सुखाचार्यैरुक्तम्। तथा च अज्ञानस्य किं लक्षणम्? अनादिभावत्वे सति ज्ञाननिवर्त्यत्वम् इति लक्षणं लभ्यते। अस्मिन् लक्षणे दलत्रयं वर्तते। अनादित्वे सति भावत्वे सति ज्ञाननिवर्त्यत्वम् इति दलत्रयं वर्तते। सामान्यतः दलकृत्यम् उक्त्वा अग्रे ग्रन्थं प्रविशामः। यतो हि ग्रन्थकारेणापि दलकृत्यम् उच्यते, किन्तु तद् पश्चादुच्यते। आदौ तु पूर्वपक्षस्य उपबृंहणार्थमेव प्रयत्नः क्रियते। तत्र अनादित्वे सति भावत्वे सति ज्ञाननिवर्त्यत्वम् इति लक्षणम्। भावत्वे सति ज्ञाननिवर्त्यत्वम् इत्येतावदेव लक्षणं यदि क्रियेत, भावत्वे सति ज्ञाननिवर्त्यत्वम् इत्येतावन्मात्रोक्तौ उत्तरज्ञाननिवर्त्ये पूर्वज्ञाने अतिव्याप्तिर्भवति। उत्तरज्ञानेन पूर्वज्ञानं निवर्तते इति सुविदितमेव अस्माभिः। उत्तरज्ञाननिवर्त्य पूर्वज्ञाने भावत्वं वर्तते, उत्तरज्ञाननिवर्त्यत्वं च वर्तते। तथा च ज्ञान भावत्वे सति ज्ञाननिवर्त्यत्वम् इति एतल्लक्षणं यदि स्यात्, तर्हि इदं लक्षणं पूर्वज्ञाने अतिव्याप्तं भविष्यति। तादृश अतिव्याप्तिवारणाय अनादित्वं विवक्षितम्। पूर्वज्ञानस्य तावत् अनादित्वं नास्ति जन्यत्वात्। तथा च उत्तरज्ञाननिवर्त्ये पूर्वज्ञाने अतिव्याप्तिवारणाय अनादीति विशेषणम्। अस्तु, अनादित्वे सति ज्ञाननिवर्त्यत्वम् इति लक्षणं भवतु। अनादित्वे सति ज्ञाननिवर्त्यत्वम् इति लक्षणं भवतु इत्युक्ते अनादिप्रागभावे अतिव्याप्तिर्भवेत्। प्रागभावस्य अनादित्वम् अभ्युपगम्यते, अनादित्वम् इति तत्र आयाति, ज्ञाननिवर्त्यत्वम् अपि तत्र अस्ति इति कृत्वा अनादिप्रागभावे अतिव्याप्तिः स्यात्। तत्र अतिव्याप्तिं वारयितुं भावत्वम् इत्यपि दलम् उपादीयते। अनादित्वे सति भावत्वे सति ज्ञाननिवर्त्यत्वम् इति उच्यते चेत् अनादिज्ञानप्रागभावे अतिव्याप्तिर्न भवति। केवलम् अनादित्वे सति भावत्वम् इत्येतावदेव लक्षणं क्रियते चेत् अज्ञानस्य लक्षणं किम्? अनादित्वे सति भावत्वम् इत्येतावदेव उच्यते चेत् अनादिभावरूपे आत्मनि अतिव्याप्तिर्भवति। आत्मनः अनादित्वं च वर्तते, भावत्वं च वर्तते इति कृत्वा अनादित्वे सति भावत्वम् आत्मनि अतिव्याप्तं भवति। तथा च आत्मनि अतिव्याप्तिवारणाय किं वक्तव्यं? ज्ञाननिवर्त्यत्वम् इत्यपि दलं योजनीयम्। आत्मनः ज्ञाननिवर्त्यत्वं तु नास्ति इत्यभिप्रायः। तथा च सामान्यतः इदं दलकृत्यमुक्तं ग्रन्थे पुनरपि दलकृत्यम् आयात्येव। तथा च अनादित्वे सति भावत्वे सति ज्ञाननिवर्त्यत्वम् अज्ञानस्य लक्षणम्, उत्तरज्ञाननिवर्त्ये पूर्वज्ञाने अतिव्याप्तिवारणाय अनादि इति विशेषणम्, अनादिप्रागभावे अनादिज्ञानप्रागभावे अतिव्याप्तिवारणाय भावत्वम् उपात्तम्, अनादिभावरूपे आत्मनि अतिव्याप्तिवारणाय ज्ञाननिवर्त्यत्वम् इति दलम्। एतावत्पर्यन्तं प्राचीनग्रन्थेषु एव वर्तते। तथापि इदं लक्षणम् एव प्रथमतः दूषितं न्यायामृतकारैः। अत्र तावत् क्रमेण अव्याप्तिः, अतिव्याप्तिः, असम्भवश्च इति त्रयः अपि दोषाः उद्भाविताः सन्ति पूर्वपक्षिभिः।
आचार्य एकः प्रश्नः अस्ति। अस्माकं सिद्धान्ते अद्वैतसिद्धान्ते ज्ञान प्राक् अभाव इति हम्म। नाम किमपि वस्तु स्वीक्रियते अस्माभिः न वा? अस्य प्रश्नस्य उत्तरं मया प्रागेव उक्तं। यद्यपि अस्माकं मते तथा न स्यात्, तथापि यदा परैः सह संवादः क्रियते तदानीं तत्र सर्वतन्त्रसिद्धान्तत्वेन अभ्युपगताः पदार्थाः अवश्यम् उपादेयाः। किञ्च विवरणकाराणां मते प्रागभावः अङ्गीकृतः इति परिभाषायाम् उक्तं। प्रागभावः यदि न अङ्गीकृतः स्यात् तर्हि अविद्यानुमाने अविद्यायाः भावरूपत्वं साधयितुं यत् अनुमानं विवरणाचार्यैः प्रणीतम् अस्ति तत्र स्वप्रागभावव्यतिरिक्तत्वविशेषणं ज्ञानप्रागभावे व्यभिचारवारणार्थमेव दत्तम् अस्ति। तर्हि यदि ज्ञानस्य प्रागभावः नाङ्गीक्रियेत विवरणप्रस्थानुसारेण तर्हि किमर्थं स्वप्रागभावव्यतिरिक्तत्वविशेषणं देयम्? तर्हि यतः विवरणाचार्यैः अविद्यानुमाने स्वप्रागभावव्यतिरिक्तत्वम् इति विशेषणं दत्तम्, अत एव तत्प्रस्थानानुसारेण ज्ञानप्रागभावः अङ्गीक्रियते इति अवश्यम् अभ्युपगन्तव्यम्। वस्तुतः पारमार्थिकदशायाम् एतादृशः कश्चित् अभावः अङ्गीकर्तव्यो वा इत्युक्ते एतादृशं प्रागभावम् अनङ्गीकृत्यापि सर्वोऽपि व्यवहारः निर्वोढुं शक्यते इति केषाञ्चित् आचार्याणाम् अभिप्रायः अस्ति। अभिप्रायभेदः दोषाय नास्ति। व्यवहारसिद्धविषयेषु अनादरात् नानाविधाः सरणयः प्राचीनैः आचार्यैः दर्शिताः सन्ति इति मम भाति। अतः यत्र परैः सह संवादः क्रियते तदानीं निर्दुष्टं लक्षणं वक्तव्यं। तैः यदि ज्ञानप्रागभावः इति कश्चित् पदार्थः अङ्गीकृतः तस्य च अनादित्वं वर्तते, ज्ञाननिवर्त्यत्वम् अपि वर्तते इति अङ्गीक्रियते, तर्हि तन्मतरीत्या तत्र अतिव्याप्तिः स्यात्। तद्वारणार्थम् अस्माभिः भावत्वम् इति दलं दीयते चेत् कोऽपि दोषो नास्ति इति मम प्रतीयते। एवं तर्हि एतावता किं जातम् इत्युक्ते चित्सुखाचार्यैः यत् लक्षणम् उक्तं तस्य सामान्यतः दलकृत्यम् उक्तं, किन्तु अस्मिन्नेव लक्षणे न्यायामृतकारैः दूषणानि अभिहितानि सन्ति। पश्यन्तु, अस्य प्रकरणस्य शरीरं कीदृशमिति वदामि। प्राधान्येन त्रीणि लक्षणानि अत्र उपपादितानि सन्ति। प्रथमं लक्षणं तु अधुना उक्तमेव मया, तत्र विस्तरेण पूर्वपक्षो भविष्यति। अव्याप्तिः, अतिव्याप्तिः, असम्भवः इति दोषत्रयम् अपि आशङ्क्यते। पश्चात् एकं लक्षणम् अत्यन्तं संक्षेपेण एकेन वाक्येन सिद्धिकारैरुच्यते। तत्र महान् पूर्वपक्षः कोऽपि न कृतः। तृतीयं लक्षणं पुनः विस्तरेण निरूप्यते। पूर्वपक्षस्य उपबृंहणं कृत्वा विमर्शादिकं कृत्वा तत्र सिद्धान्तः अभिधीयते। एवं रूपेण अज्ञानस्य त्रीणि लक्षणानि अस्मिन् प्रकरणे चिन्तनीयानि सन्ति। प्रथमं तु लक्षणम् इदमेव, अनादिभावत्वे सति ज्ञाननिवर्त्यत्वम्। एतावत् उपोद्घातरूपेण किञ्चित् उक्त्वा इतः परं ग्रन्थानुसारेण किञ्चित् उच्यते। तत्र न्यायामृतकारैः प्रथमतः अव्याप्तिः उद्भाविता वर्तते। इदम् अज्ञानस्य लक्षणं, तर्हि सर्वेषु अज्ञानेषु समन्वयो भवेत्। किन्तु न्यायामृतकाराः किं वदन्ति? तूलाज्ञाने इदं लक्षणम् अव्याप्तं वर्तते। शुक्त्यवच्छिन्नचैतन्यावारकं यत् अज्ञानं वर्तते, शुक्त्यवच्छिन्न चैतन्य आवारके अज्ञाने इदं लक्षणं न आयाति। कथम्? अनादित्वे सति भावत्वे सति ज्ञाननिवर्त्यत्वम् इति खलु लक्षणमुक्तं। शुक्त्यवच्छिन्न चैतन्यावारकम् अज्ञानं तु सादि वर्तते। पश्यन्तु, शुक्तेः सादित्वं वर्तते, अत एव शुक्त्यवच्छिन्न चैतन्यस्यापि सादित्वम्। अत एव तादृशचैतन्य आवारकस्य अज्ञानस्य अपि सादित्वम्। तथा च शुक्त्यवच्छिन्न चैतन्यावारकम् अज्ञानं तूलाज्ञानम् इति परिभाषादौ पदप्रयोगो वर्तते। तस्मिन् शुक्त्यवच्छिन्न चैतन्य आवारके अज्ञाने अनादित्वं नास्ति, भावत्वं स्यात्,
ज्ञाननिवर्त्यत्वम् अपि स्यात्, किन्तु अनादित्वं नास्ति इति कृत्वा तत्र अव्याप्तिर्भवति। इदमपि अज्ञानमेव, अज्ञानलक्षणलक्ष्यत्वं शुक्त्यवच्छिन्न चैतन्य आवारके अज्ञाने वर्तते एव, किन्तु अस्मिन् लक्ष्ये, अस्मिन् लक्ष्यैकदेशे अनादित्वं नास्ति। अनादित्वे सति भावत्वे सति ज्ञाननिवर्त्यत्वं तथा सति न आयाति, अतः अस्य लक्षणस्य अव्याप्तिः इति प्रथमो दोषः। द्वितीयः दोषः कः इत्युक्ते अनिर्वचनीयस्य अभावस्य उपादानभूतं यत् अज्ञानं तस्मिन् अज्ञाने भावत्वं नास्ति इति कृत्वा तत्र पुनरपि अव्याप्तिर्भवति इति शंका। इदं किञ्चित् उपपादनीयं वर्तते। शुक्तौ इदं रजतम् इति भ्रमो जातः, तत्र वेदान्तिभिः अनिर्वचनीयस्य रजतस्य उत्पत्तिः स्वीक्रियते। अनिर्वचनीयस्य रजतस्य उपादानकारणं किम् इत्युक्ते शुक्त्यवच्छिन्न चैतन्यावारिका अविद्या एव रजताकारेण परिणमते इति अस्माकं प्रक्रिया। तर्हि भ्रमस्थले अनिर्वचनीयः पदार्थः उत्पद्यते इति वेदान्तिभिः स्वीक्रियते इति अस्माभिः अवगतम् एव। तर्हि यदा घटवति भूतले घटाभावभ्रमो भवति, वस्तुतः भूतले घटो वर्तते, किन्तु दोषवशात् कस्यचित् भ्रान्तिः घटाभाववद् भूतलम् इति कस्यचित् भ्रान्तिर्भवति। तर्हि अस्यां भ्रान्तौ घटाभावो विषयः। तर्हि तादृशस्थले अनिर्वचनीयः घटाभावः स्वीकर्तव्यः। शुक्तौ इदं रजतम् इति यदा भ्रमो भवति तर्हि तादृशस्थले अनिर्वचनीयं रजतम् अङ्गीक्रियते खलु। तद्वत् घटवति भूतले घटाभावभ्रमः जातश्चेत् तत्र अनिर्वचनीयः घटाभावः उत्पद्यते इति वेदान्तिना वक्तव्यम्। अस्तु, कः क्लेशः? यथा तत्र दृष्टान्ते शुक्तिरूप्यम् अनिर्वचनीयम् उत्पद्यते, तस्य च अनिर्वचनीयस्य रूप्यस्य उपादानकारणं शुक्त्यवच्छिन्न चैतन्य आवारकम् अज्ञानम्। तद्वदेव यदि प्रकृतस्थले दार्ष्टान्तिके अनिर्वचनीयः घटाभावः उत्पद्यते इति स्वीकर्तव्यम्, तर्हि तस्य अभावस्य उपादानकारणं किञ्चित् अज्ञानं स्वीकर्तव्यम्। तत्रापि भूतलावच्छिन्न अथवा घटवद्भूतलावच्छिन्न चैतन्यावारकम् अज्ञानं घटाभावाकारेण परिणमते इति तत्रापि वक्तव्यम्। तर्हि तादृशम् अज्ञानं घटाभावस्य उपादानमिति वक्तव्यम्। किन्तु अस्ति अत्र कश्चित् क्लेशः। अभावस्य उपादानभूतं यत् अज्ञानं तत्र भावत्वं न भवितुमर्हति। अभावस्य उपादाने भावत्वं न भवितुम् अर्हति। अभावस्य यत् उपादानकारणम् अज्ञानं तस्मिन् अज्ञाने भावत्वं नास्ति। अनादित्वे सति भावत्वे सति ज्ञाननिवर्त्यत्वम् इति खलु अज्ञानस्य लक्षणं क्रियते, किन्तु अधुना प्रतिपादितरीत्या अनिर्वचनीय घटाभावस्य यत् उपादानम् अज्ञानं तस्मिन् भावत्वं नास्ति इति कृत्वा तस्मिन् अज्ञाने लक्षणं न आयाति। अतः अपि लक्षणस्य अव्याप्तिर्भवति इति द्वितीयो दोषः। एतदुपरि किञ्चित् चिन्तनं कर्तुं शक्यते। अभावस्य उपादानभूतं यत् अज्ञानं तत्र भावत्वं नास्ति इति उक्तम्, किन्तु तत्र भावत्वं भवति चेत् कोऽपि क्लेशः अस्ति वा? अभावस्य उपादानकारणं
भावरूपं किञ्चित् स्वीक्रियते चेत् कोऽपि क्लेशः अस्ति वा? अस्ति क्लेशः इति पूर्वपक्षिणा उच्यते। अभावस्य यदि भावोपादानकत्वं स्वीक्रियते तर्हि कश्चित् क्लेशः अस्ति। पश्यन्तु, अहं जागरूकतया तादृशपदप्रयोगं कुर्वन्नस्मि यतोहि पङ्क्तिपठनावसरे तादृशपदानि पुनरायान्ति, अनन्तरं तत्र समन्वये क्लेशः स्यात्। तन्मा भूत् इति कृत्वैव जागरूकतया तानि एव पदानि उपयुज्य अर्थः बोधयितुं शक्यते न वा इति प्रयत्नः मया क्रियमाणः अस्ति। पश्यन्तु, अभावस्य भावोपादानकत्वं यदि स्यात्, अभावः भावोपादानकः यदि स्यात्, मया बहुधा इदं कक्ष्यायाम् उपपादितं कप् प्रत्ययं दृष्ट्वा बहुव्रीहि समासः अत्र कर्तव्यः इति ज्ञातव्यम्। भावः उपादानं यस्य अभावस्य सः अभावः भावोपादानकः। अभावः भावोपादानकः, अभावे भावोपादानकत्वम्। अभावस्य भावोपादानकत्वम् अङ्गीक्रियते चेत् कोऽपि क्लेशः अस्ति वा इति प्रश्नः। पश्यन्तु, क्रमं स्मरन्तु। अनिर्वचनीयस्य अभावस्य यत् उपादानभूतम् अज्ञानं तस्मिन् भावत्वं नास्ति इति कृत्वा तस्मिन् अज्ञाने लक्षणस्य व्याप्तिर्भवति इति उक्तम्। तदुपरि अग्रिमं सोपानं किं? भोः, अभावस्यापि भावोपादानकत्वं भवतु, का हानिर्स्यात्? अस्माकं कापि क्षतिरस्ति वा? अभावस्य भावः उपादानम् इति स्वीक्रियते चेत् कोऽपि दोषः अस्ति वा इत्युक्ते दोषः अस्ति। उपादानोपादेययोः साजात्यं किल अपेक्षितम्। यदि अभावस्य भावोपादानकत्वं स्वीक्रियते तर्हि असत्यस्य अपि सत्योपादानकत्वं कुतः न स्वीक्रियते? अभावस्य यदि भावरूपम् उपादानकारणं भवितुमर्हति तर्हि असत्यस्य अपि सत्यम् उपादानकारणं भवितुम् अर्हति। तत्र कोऽपि क्लेशः न दृश्यते। समानं स्थलम्। अभावस्य भावोपादानकत्वं स्वीक्रियते चेत् असत्यस्य सत्योपादानकत्वं स्वीक्रियताम्। असत्यस्य शुक्तिरूप्यस्य चैतन्यमेव उपादानकारणं भवतु। किमर्थम् उपादानकारणत्वेन अज्ञानं स्वीक्रियते? असत्यस्य शुक्तिरूप्यस्य असत्यस्य सर्पस्य चैतन्यमेव उपादानक सत्यं चैतन्यमेव उपादानकारणं भवतु। भवता तु महता आग्रहेण तत्रापि अज्ञानमेव उपादानकारणमिति कल्प्यते। क्लुप्तेन एव कारणता निर्वाहः संभवति चेत् किमर्थं कारणत्वं किञ्चित् कल्पनीयम्? असत्यस्य शुक्तिरूप्यादेः सत्योपादानकत्वं कुतो न स्यात् इति एकः आक्षेपः तत्र कर्तुं शक्यते। पश्यन्तु, तर्करूपः अयम् आक्षेपः। कस्य प्रश्नस्य उत्तरं क्रियते? क्रमं स्मरन्तु। घटवति भूतले घटाभाववत् भूतलम् इत्याकारकः भ्रमो जातः। अस्मिन् भ्रमे घटाभावो विषयः। अयञ्च घटाभावः अनिर्वचनीयः उत्पन्नः इति वेदान्तिना वक्तव्यम्। तर्हि घटाभावस्य उपादानकारणं किञ्चित् अज्ञानं स्वीकर्तव्यम्। किन्तु घटाभावस्य उपादानं यत् अज्ञानं तत्र भावत्वं न भवितुमर्हति। अभावस्य भावोपादानकत्वं नास्ति इति कृत्वा तत्र यदि कश्चित् वदेत् अभावस्यापि भावोपादानकत्वं भवतु तर्हि तं प्रति वक्तव्यं, यदि अभावस्य भावोपादानकत्वं स्वीक्रियते तर्हि असत्यस्य सत्योपादानकत्वं कुतः न स्वीक्रियते? असत्यस्यापि सत्यमेव उपादानकारणं भवतु।
शुक्तिरजतस्य सर्पस्य घटपटादि प्रपञ्चस्य ब्रह्मैव चैतन्यमेव उपादानकारणं भवतु किमर्थं परिणाम्युपादित्वे उपादानत्वेन अज्ञानं वा अविद्या वा माया वा त्वया स्वीक्रियते इति प्रश्नो भवति। अस्तु इदमपि यदि अङ्गीकुर्यात् अस्तु चैतन्यमेव तादृशस्थले उपादानम् असत्यस्य सत्यं चैतन्यमेव उपादानम् असत्यस्य मिथ्याभूतस्य शुक्तिरूप्यस्य सर्पस्य घटपटादि प्रपञ्चस्य च सत्यभूतं चैतन्यमेव उपादानम् उपादानत्वेन अज्ञानं तत्र अस्माभिः न कल्प्यते इति यदि स्वीक्रियेत तर्हि कः क्लेशः? यदि एतेषां शुक्तिरूप्यादीनां घटपटादि प्रपञ्चस्य च अज्ञानमुपादानं न सत्यं किञ्चिदुपादानं स्वीक्रियते तर्हि तेषां ज्ञानान्निवृत्तिर्न स्यात्। यदि घटपटादि प्रपञ्चस्य शुक्तिरूप्यादेश्च सत्यं किञ्चित् उपादानं स्यात् अज्ञानं मिथ्याभूतं तस्य उपादानं यदि न स्यात् तर्हि तेषां ज्ञाननिवर्त्यत्वमेव न स्यात् सत्यस्य ज्ञानान्निवृत्तिर्न भवति। इयं तत्र युक्तिः अवश्यम् असत्यम् अज्ञानमेव तत्र उपादानं वाच्यं तस्मिंश्च अज्ञाने भावत्वं न आयाति अतः तत्र अव्याप्तिर्भवति इति दोषद्वयं पूर्वपक्षिणा प्रथमतः प्रदर्शितम्। पश्यन्तु पंक्तिसमन्वयः जागरूकतया कर्तव्यः। मया सर्वांशेन पूर्वपक्षः उक्तः अस्ति किन्तु पंक्तिः तु अत्यन्तं संक्षिप्ता वर्तते। अग्रिमया पंक्त्या सह का संगतिः इति सम्यक् ज्ञायते चेदेव महावाक्यार्थः अवगन्तुं शक्यते। अतः श्रद्धया पंक्तिसमन्वयार्थं यत्नः सर्वैरस्माभिः कर्तव्यः। प्रथमतः काश्चन पंक्तयः मया पठ्यन्ते सम्यक् समन्वयो भवति न वा इति वदन्तु। अथ केयमविद्या न तावत् अनादिभावरूपत्वे सति ज्ञाननिवर्त्या सा अनादिभावरूपत्वे सति ज्ञाननिवर्त्या अविद्या इति न कुतः इत्युक्ते दोषद्वयं प्रदर्शयति। अव्याप्तिः अतिव्याप्तिः असम्भवश्च पश्चात् चिन्तनीयौ। इदानीम् अव्याप्तिः स्थलद्वये उच्यते। कुत्र? सादिशुक्त्यवच्छिन्न चैतन्यावारके अज्ञाने अव्याप्तेः तस्य अनादित्व अभावात्। सादित्वं शुक्तौ विशेषणं शुक्तिः सादिः शुक्ते सादित्वे तदवच्छिन्नं चैतन्यम् अपि सादि तदवच्छिन्नं चैतन्यं यदि सादि तर्हि तदावारकम् अज्ञानमपि सादि तर्हि तस्मिन् अज्ञाने अनादित्वं नास्ति। भावत्वे सति ज्ञाननिवर्त्यत्वं स्यान्नाम किन्तु अनादिभावत्वे सति ज्ञाननिवर्त्यत्वम् इति लक्षणं न आयाति इति कृत्वा अव्याप्तिर्भवति। सादिशुक्त्यवच्छिन्न चैतन्यावारक अज्ञाने अव्याप्तेः तस्य अनादित्व अभावात्। इतोपि अन्यस्मिन् स्थले अव्याप्तिः प्रदर्श्यते अग्रिमया पंक्त्या। अभावोपादान अज्ञाने च भावत्व अभावात् तत्र अव्याप्तिः। अभावस्य उपादान कारणं यत् अज्ञानं तस्मिन् अज्ञाने भावत्वं नास्ति। इदानीम् अभावस्य उपादान कारणं किमर्थं चिन्त्यते इत्युक्ते तादृशं स्थलम् अस्माभिः परिभाषादौ अपि दृष्टमस्ति। घटवति भूतले घटाभावभ्रमो जातश्चेत् तस्मिन् भ्रमे यो विषयः घटाभावः तस्य अनिर्वचनीयस्य उत्पत्तिः अवश्यं स्वीकर्तव्या। तर्हि अनिर्वचनीयः घटाभावः उत्पद्यते इत्युक्ते तत्र उपादान कारणं किम् इति जिज्ञासायाम् अज्ञानं किञ्चित् उपादानत्वेन स्वीकर्तव्यम्। किन्तु तादृशस्य अभावस्य उपादानं यत् अज्ञानं तस्मिन् भावत्वं न स्यात्। अभावोपादान अज्ञाने भावत्वं न स्यात्। अतः तत्र अव्याप्तिः।
भोः अभावस्य उपादानभूतं यत् अज्ञानं तत्र भावत्वं स्वीक्रियते चेत् कः दोषः इति अग्रिमया पंक्त्या उच्यते। अभावस्य भावोपादानकत्वे असत्यस्यापि सत्योपादानकत्वं स्यात्। असत्यस्य शुक्तिरजतस्य असत्यस्य रज्जुसर्पस्य असत्यस्य घटपटादि प्रपञ्चस्यापि सत्यं चैतन्यम् एव उपादानं स्यात्। तादृश असत्य पदार्थ उपादानत्वेन अज्ञानं नैव कल्पनीयं स्यात्। चैतन्यं तु स्वप्रकाशतया सिद्धं वर्तते, तदेव च चैतन्यम् एतेषां पदार्थानाम् उपादानं भवतु। उपादानं किञ्चित् अज्ञानं किमर्थं स्वीकर्तव्यम्? अभावस्य भावोपादानकत्वं स्वीकर्तुं शक्यते चेत् असत्यस्यापि सत्योपादानकत्वं स्यात्। न च इष्टापत्तिः। कुतः? अग्रिमे वाक्ये तस्य उपरि दोषः उच्यते। अज्ञान अनुपादानकत्वे तस्य ज्ञानात् निवृत्तिः न स्यात्। यदि असत्यस्य उपादानं सत्यं चैतन्यमिति स्वीक्रियते, अज्ञानं तस्य उपादानं न इति यदा स्वीक्रियते तर्हि कः दोषः? अज्ञानं यदि उपादानं तर्हि केवलम् अज्ञानोपादानकस्य मिथ्यापदार्थस्य ज्ञाननिवर्त्यत्वं भवति। सत्यं यदि उपादानं तर्हि कथं ज्ञानान्निवृत्तिः स्यात् इति प्रश्नः। अज्ञान अनुपादानकत्वे तस्य ज्ञानात् निवृत्तिः न स्यात् इति। एतावत्पर्यन्तं पूर्वपक्षो वर्तते। इतः परं सिद्धान्तः। सिद्धान्तः सरलः। शुक्त्यवच्छिन्न चैतन्यावारके अज्ञाने अव्याप्तिः। कुतः? तदज्ञानं साधि इति पूर्वपक्षिणा उक्तम्। किन्तु वस्तुतः भ्रान्त्या एव अयं प्रश्नः। वेदान्तिभिः कुत्रापि तूलाज्ञानस्य साधित्वं नैव स्वीकृतम् अस्ति। तूलाज्ञानमित्युक्ते मूलाज्ञानस्य अवस्थाविशेषः। मूलाज्ञानस्य अनादित्वात् तूलाज्ञानमपि अनादि। तर्हि शुक्तेः साधित्वं वर्तते खलु? सत्यं, शुक्तेः साधित्वं भवतु, शुक्तौ खलु साधित्वं। तावता अज्ञानस्य वा चैतन्यस्य वा साधित्वं न आयाति। तेन किमुक्तं? शुक्तेः साधित्वे तदवच्छिन्न चैतन्यस्यापि साधित्वं, चैतन्यस्य साधित्वे तदावारकस्य अज्ञानस्यापि साधित्वम् इति उक्तम्। इदं न उचितम्। कुतः इत्युक्ते महाकाशः एकः वर्तते, नित्यः वर्तते इति स्वीक्रियताम्। घटः यदा उत्पन्नः तदानीं घटाकाशः इति व्यवहारः कर्तुं शक्यते। किन्तु तत्र उत्पत्तिः कस्य? घटाकाशस्य उत्पत्तिर्नास्ति, अवच्छेदकस्य घटस्यैव उत्पत्तिः। यावत्पर्यन्तं घटो नासीत् तावत्पर्यन्तं घटाकाश इति व्यवहारो नासीत्। किन्तु घटः यदा उत्पन्नः तदा घटाकाश इति व्यवहारः कर्तुं शक्यते, तदन्यत्। किन्तु घटाकाश उत्पन्नः इति केनापि उच्यते वा? घटः खलु उत्पन्नः, घटस्तु आकाशस्य अवच्छेदकः। तद्वत् प्रकृतेऽपि शुक्तिः चैतन्यस्य अवच्छेदिका। शुक्त्यवच्छिन्नं तत् चैतन्यं, तावता अज्ञानस्य साधित्वं न आयाति। पश्यन्तु, तत्र एकः नियमः अस्ति। संक्षेप शारीरक आचार्याणाम् इदं प्रसिद्धं वचनम्। आश्रयत्व विषयत्व भागिनी निर्विभाग चितिरेव केवला इति। अज्ञानस्य आश्रयः अपि अनादिशुद्धं चैतन्यं। निर्विभागचितिः शुद्धं चैतन्यम् एव तस्य आशयः। निर्विभागचितिः इत्युक्ते शुद्धं चैतन्यम्। अज्ञानस्य आश्रयः अपि शुद्धं चैतन्यम्, अज्ञानस्य विषयः अपि शुद्धं चैतन्यम्। तर्हि इदं यत् तूलाज्ञानत्वेन व्यवह्रियते तदपि अज्ञानं शुद्धचैतन्यमेव आश्रित्य तिष्ठति, शुद्धचैतन्यमेव विषयीकरोति। तर्हि शुक्तिः किं करोति? शुक्तिः तादृशचैतन्यस्य अवच्छेदं करोति। शुक्तेः साधित्वे शुक्त्यवच्छिन्न चैतन्यस्य साधित्वं न आयाति, न वा तादृशचैतन्य आवारकस्य अज्ञानस्य साधित्वम् इति प्रथमतः समाधानम् उच्यते। अत्र ब्रूमः रूप्योपादान अज्ञानम् अपि अनादि चैतन्य आश्रितत्वात् अनादि एव। अयम् अस्माकं सिद्धान्तः विवरणादि ग्रन्थेषु विस्तरेण
प्रतिपादितो वर्तते। परिभाषायामपि टीकायाम् अयम् अंशः उपपादितः स्यादेव। पश्यन्तु, अज्ञानं तु अनादिशुद्धचैतन्याश्रितमेव, अतः तदपि अनादि। तत्र किं मानम् इत्युक्ते एतादृशं वचनं सर्वत्रापि तत्र प्रमाणत्वेन उपन्यस्यते। आश्रयत्व विषयत्व भागिनी निर्विभागचितिरेव केवला इति संक्षेप शारीरक आचार्याणां मतम्। अज्ञानम् अनादिचैतन्याश्रितम्, अतः अज्ञानस्य अपि अनादित्वं स्वीकर्तव्यमेव। तर्हि सादिशुक्तिः किं करोति? शुक्तेः सादित्वं वर्तते। सा सादिः शुक्तिः किं करोति? तादृशचैतन्यस्य अवच्छेदं करोति। इदमस्माभिः घटाकाशदृष्टान्तेन स्पष्टम् अवगन्तुं शक्यते। आकाशस्य नित्यत्वेति घटाकाशः इति किञ्चित् व्यवहारप्रयोजकीभूतः घटः उत्पद्यते, तावता आकाशः उत्पद्यते वा? घटाकाशः इति व्यवहर्तुं शक्यते घटस्य उत्पत्त्यनन्तरम् इति अन्यदेतत्, किन्तु आकाशः तत्र विशेष घटाकाशः, तत्र घटविशिष्टः आकाशो वा घटोपहितः आकाशो वा आकाशः उत्पद्यते वा इति सम्यक् चिन्तयन्तु। आकाशस्तु न उत्पद्यते। घटः किं करोति? घटः आकाशस्य अवच्छेदं करोति। मठाकाशापेक्षया घटाकाशं व्यावर्तयति। महाकाशः अन्यः घटाकाशः अन्यः इति अवच्छेदं कल्पयति, तावदेव तस्य कार्यं। तद्वत् प्रकृतेऽपि शुक्त्यादिकं तु तद् अवच्छेदकम् इति ग्रन्थकारेण उच्यते। अतः तूलाज्ञानम् अनादि एव। तत्र इदं स्मरन्तु, मूलाज्ञानस्य अवस्था विशेषः खलु तूलाज्ञानम्। मूलाज्ञानस्य अनादित्वे तदवस्था विशेषरूपस्य तूलाज्ञानस्यापि अनादित्वमेव वर्तते। शुक्तेः सादित्वं वर्तते इत्युक्ते शुक्तेः सादित्वे चैतन्यस्य सादित्वं न आयाति। शुक्तिः किं करोति? चैतन्यस्य अवच्छेदं करोति। चैतन्यं न उत्पादयति शुक्तिः, तद् ज्ञातव्यं। घटः घटाकाशं न उत्पादयति। अत्र आचार्य अवस्था विशेषस्य अवस्था शब्दस्य कः तात्पर्यः? अयम् अत्र मूलाज्ञानस्य अवस्था विशेषः, अत्र अवस्था नाम किम्? किमपि परिवर्तनं जातः अस्ति अज्ञाने? अवस्था शब्दस्य तात्पर्यं मया सम्यक् न ज्ञायते। एवम् अवस्था किमुदाहरणं वक्तव्यम्? इदानीं तत्र जलं यस्मिन् पात्रे स्थाप्यते, तज्जलं तत्पात्रस्य आकारं भजते, तावता सः जलस्य आकारः इति वक्तुं शक्यते वा? सः अवस्था विशेषः इति। जलस्य यदा हिमरूपेण परिणामो भवति तावता जलम् अपगच्छति वा? जलत्वम् अपगच्छति वा? हिमरूपेण विद्यमाने जले अपि जलत्वं वर्तते, द्रवरूपेण विद्यमाने जले अपि जलत्वं वर्तते एव, किन्तु हिमः कः इत्युक्ते जलस्य अवस्था विशेषः इति। यथा व्यवहारः तद्वत् तूलाज्ञानं मूलाज्ञानस्य अवस्था विशेषः इति। सादिना पदार्थेन अवच्छिन्न चैतन्य विषयकं यत् तत् तूलाज्ञानमिति उच्यते। शुद्ध ब्रह्म विषयकं यत् तत् मूलाज्ञानमिति उच्यते। पदार्थे वैलक्षण्यं नास्ति, व्यवहारे वैलक्षण्यमस्ति। अस्माकं विवक्षानुसारेण व्यवहारः भिद्यते, व्यवहार एव भिद्यते, पदार्थो न भिद्यते। यदा तदेव अज्ञानं शुद्धचैतन्य विषयकं तदा तदेव अज्ञानं मूलाज्ञानमिति पदेन व्यपदिश्यते। यदा तस्य चैतन्यस्य अवच्छेदं कर्तुं कश्चित् पदार्थो जायते, इदानीम् अवच्छेदं कर्तुं पदार्थो न जायते, पदार्थो जायते चेत् तेन पदार्थेन चैतन्यस्य अवच्छेदो भवति, तदानीं तादृश शुक्त्यवच्छिन्न चैतन्य विषयकं यत् अज्ञानं तत् तूलाज्ञानमिति पदेन व्यवह्रियते इति। व्यवहारे भेदः न तु पदार्थे भेदः इति ज्ञातव्यम्। तथा च किं जातं पश्यन्तु, अत्र पङ्क्तिं पठामि। अत्र ब्रूमः रूप्योपादान अज्ञानमपि अनादिचैतन्य आश्रितत्वात् अनादि एव। उदीच्यं शुक्त्यादिकं तु तदवच्छेदकम् इति न तत्र अव्यापि। उदीच्यं नाम पाश्चात्यं, पश्चात् यस्य उत्पत्तिर्भवति, पश्चाद्भवं पाश्चात्यं, पश्चात् यत् जायते तत्तु अवच्छेदं करोति। तावता अज्ञान विषयत्वम् अन्यत्र अज्ञानस्य सादित्वं न आयाति।
इदं प्रथमस्य समाधानं जातं। द्वितीयं किं पृष्टमासीत्? अभावस्य उपादानकारणं यत् अज्ञानं तस्मिन् भावत्वं नास्ति इति। तत्र समाधानं सम्यक् स्मरन्तु। चित्सुखाचार्यैरपि इदं विस्तरेण उपपादितमेव। अनादिभावत्वे सति ज्ञाननिवर्त्यत्वम् इति तैः लक्षणमुक्तं, किन्तु तेषामपि भावत्वे तात्पर्यं नास्ति। अभाववैलक्षण्यं तस्मिन् अज्ञाने वर्तते इति बोधयितुं भावत्वम् इति दलम् उपात्तं। वस्तुतः अज्ञानं भावाभाव उभयविलक्षणमेव। भावत्वेन वा अभावत्वेन वा अज्ञानस्य निर्वचनं कर्तुं न शक्यते। तत्र यथा सदसद्भ्यामनिर्वचनीयं तद्वत् विवेकचूडामण्यादिग्रन्थेषु इदं स्पष्टम् उपपादितं यत् सावयवत्वेन निरवयवत्वेन वा निर्वचनं कर्तुं न शक्यते। भिन्नत्वेन अभिन्नत्वेनापि निर्वचनं कर्तुं न शक्यते। भावत्वेन अभावत्वेन च अज्ञानस्य निर्वचनं कर्तुं न शक्यते। तर्हि अज्ञानं कीदृशं? भावरूपम् इति अस्माकम् आग्रहो नास्ति। अभाववैलक्षण्यं वर्तते इति सूचयितुं भावपदं तत्र निक्षिप्तं वर्तते। तदपि कुतः निक्षेप्तव्यम् इत्युक्ते तार्किकाणां मते अज्ञानम् इत्युक्ते ज्ञानाभावः। अज्ञानम् इति पदं श्रुत्वा ज्ञानाभावः विवक्षितः इति भ्रान्तिर्माभूत् इत्येतदर्थं भावपदं निक्षिप्तं। वस्तुतः अज्ञानस्य भावत्वे तात्पर्यं नास्ति। भावत्वेन वा अभावत्वेन वा अज्ञानं निर्वक्तुं न शक्यते। यथा सत्त्वेन वा असत्त्वेन वा निर्वक्तुं न शक्यते, यथा वा सावयवत्वेन वा निरवयवत्वेन वा अज्ञानं निर्वक्तुं न शक्यते, तद्वत् भावत्वेन अभावत्वेन वा अभावस्य निर्वचनं न भवितुमर्हति। अतः अत्र लक्षणे भावपदम् अभाववैलक्षण्यसूचनाय इति चित्सुख्यामपि स्पष्टमस्ति। अत्र आचार्याः तत् स्मारयन्ति। भावत्वञ्च अत्र अभावविलक्षणत्वमात्रं विवक्षितम्। तथा च किं जातम्? अज्ञानं भाव अभाव उभयविलक्षणं। तर्हि तादृशम् अज्ञानं भावस्यापि उपादानं भवति, अभावस्यापि उपादानं भवति। कः क्लेशः? पूर्वपक्षिणा किं पृष्टम्? अभावस्य यत् उपादानं तत्र भावत्वं न भवितुमर्हति इति। अभावत्वं खलु स्यात् इति आशयेन तेन प्रश्नः कृतः। अस्माभिः किम् उत्तरम् उच्यते इत्युक्ते भावस्यापि उपादानं भावाभावविलक्षणमज्ञानम्, अभावस्यापि उपादानं भावाभावविलक्षणमज्ञानमेव। कोऽपि क्लेशो नास्ति। एकः प्रश्नः अवशिष्यते। कः प्रश्नः इत्युक्ते उपादान उपादेययोः साजात्यमपेक्षितं खलु। इदानीं भावस्य उपादानं भावाभावविलक्षणमज्ञानम्, अभावस्यापि उपादानं भावाभावविलक्षणमज्ञानमिति उच्यते चेत् उपादान उपादेययोः कार्यकारणयोः समानजातीयत्वं नैव आगतम्। तथा सति असत्यस्यापि सत्योपादानकत्वं स्यात् इति प्रश्नः एकः अनुवर्तते। भावस्य भावाभावविलक्षणमज्ञानमुपादानम्, अभावस्यापि भावाभावविलक्षणमज्ञानमुपादानं चेत् कार्यकारणयोः साजात्यं नास्ति। तथा सति पूर्वोक्तः प्रश्नः अवशिष्यते। असत्यस्यापि सत्यम् उपादानं स्यात् इति प्रश्नः अस्ति। तस्य उत्तरं वक्तव्यं। पश्यन्तु, भावत्वञ्च अत्र अभावविलक्षणत्वमात्रं विवक्षितम्। अतः आरोपित अभाव उपादान अज्ञाने अपि अभावविलक्षणत्व स्वीकारान्नाव्याप्तिः। इदं जातम्। एतदुपरि कः प्रश्नः आसीत्? सजातीयोपादानकत्व नियमः अस्ति खलु, तस्य नियमस्य भवता त्यागः कृतः। उपादानेन सजातीयेन भवितव्यम् इति नियमानुरोधेन एव खलु असत्यस्य असत्यम् अज्ञानम् उपादानमिति त्वया स्वीकृतमासीत्। सः नियमः नाङ्गीक्रियते चेत् उपादान साजात्यम् उपादेयस्य अथवा उपादेय साजात्यम् उपादानस्य इति द्वयोः समानजातीयत्वनियमः यः अस्ति सः नाङ्गीक्रियते चेत् किं स्यात्? असत्यस्यापि सत्योपादानकत्वं स्यात् खलु इति एकः प्रश्नः। तत्र सरलं समाधानम्। इदं समाधानं परिभाषायाम् अनुपलब्धिपरिच्छेदेपि
अनुपलब्धि परिच्छेदे अन्ते प्रामाण्यवाद निरूपणात् प्राक्तने भागे इदम् अस्ति भवन्तः तद् द्रष्टुं शक्नुवन्ति। किं समाधानम् इत्युक्ते उपादानोपादेययोः साजात्यमपेक्षितं किन्तु अत्यन्तसाजात्यं नापेक्षितम्। कश्चित् धर्मः समानो भवेत् तावदेव विवक्षितमस्ति। सर्वांशेन साजात्यमस्ति चेत् अत्यन्तं साजात्यमस्ति चेत् कार्यकारणभावः एव न स्यात्। अतः केनचिदंशेन वैलक्षण्यम् अस्ति केनचिदंशेन सालक्षण्यम् अस्ति चेत् पर्याप्तम्। उपादान उपादेययोः सालक्षण्यम् अपेक्षितं साजात्यम् अपेक्षितं किन्तु अत्यन्त साजात्यं न अपेक्षितम्। अत्यन्त साजात्यम् अस्ति चेत् कार्यकारणभाव व्याहति स्यात् इति तस्य प्रसिद्धं समाधानम्। तदेव वदन्ति न च सजातीय उपादानकत्व नियमः अन्यथा असत्यस्यापि सत्यमुपादानं स्यात् इति वाच्यम्। इदं न च वाच्यम्। कुतः सर्वथा साजात्ये सर्वथा वैजात्ये च उपादानोपादेय भाव अदर्शनेन इदं स्मर्तव्यम्। द्वयोः अत्यन्त वैलक्षण्यमस्ति चेदपि उपादानोपादेय भावो न भवति। द्वयोः अत्यन्तं साजात्यमस्ति चेदपि उपादानोपादेय भावो न भवति। तर्हि कयोरुपादानोपादेय भावः केनचिदंशेन साजात्यमपेक्षितं केनचिदंशेन वैधर्म्यं च अपेक्षितम्। तथा साजात्यस्य वैजात्यस्य वा आपादयितुम् अशक्यत्वात्। न हि अत्र पङ्क्तौ शोधनमस्ति पश्यन्तु। न हि कार्याकार कारणाकारयोः अभेदे कार्यकारणभावः कार्यकारणयोः अभेदे कार्यकारणभावः न हि इति तत्र स्टेट्मेंट वर्तते। इदं प्रसिद्धमेव। यत्र ययोः उपादानोपादेय भावो वक्तव्यः तत्र अत्यन्त साजात्यमपि न भवेत् अत्यन्त वैजात्यमपि न भवेत्। किं तर्हि भवेत्? कश्चित् अंशः समानजातीयो भवेत् अन्यः सर्वोऽपि अंशः विजातीयश्चेत् क्लेशो नास्ति। तर्हि सत्यस्यापि असत्यस्यापि सत्यम् उपादानं स्यात् इति यः आक्षेपः तस्य परिहारः वक्तव्यः। ओहो असत्यस्य सत्यम् उपादानं न स्वीक्रियते इत्यत्र कारणद्वयम्। असत्यस्य यदि सत्यम् उपादानं स्यात् शुक्तिरजतस्य यदि चैतन्यम् उपादानं स्यात् तर्हि चैतन्यस्य कदापि निवृत्तिर्नास्ति इति कृत्वा शुक्तिरूप्यस्यापि कदापि निवृत्तिर्न स्यात्। सत्यस्य अबाधितत्वं खलु तर्हि तस्य बाधा एव नास्ति चेत् उपादानकारणमेव न नश्यति चेत् उपादेयमपि अनुवर्तेत। इदमेकं कारणम्। इयं समीचीना युक्तिः अवश्यं स्मर्तव्या वर्तते। असत्यस्य सत्योपादानकत्वं स्यात् इति तेन आपादितं तन्न आपादयितुं शक्यते। तत्र कारणद्वयम्। असत्यस्य सत्यम् उपादानं स्वीक्रियते चेत् सत्यस्य बाधो न भवति इति कृत्वा सत्यस्य निवृत्तिर्न भवति इति कृत्वा उपादानस्य नाश एव नास्ति चेत् उपादेयम् अपि अनुवर्तेत उपादेयस्यापि नाशो न स्यात्। अतः अवश्यं शुक्तिरूप्यादीनां निवृत्तिर्वा बाधो वा दृश्यते तर्हि उपादानस्यापि तत्र नाशो भवति इति अवश्यं वक्तव्यं। तर्हि तत्र रूप्यस्थले सत्यमेव उपादानमिति नैव आपादयितुं शक्यते। इयमेका युक्तिः। अपरा युक्तिः का इत्युक्ते सत्यस्य अपरिणामित्वं वर्तते। सत्यस्य चैतन्यस्य कूटस्थनित्यत्वं वर्तते तस्य परिणाम एव न भवति इति द्वितीया युक्तिः। पश्यन्तु। सत्यस्य तु असत्योपादानत्वे सत्यस्य निवृत्त्यसंभवेन तदुपादेयस्य असत्यस्य अपि निवृत्तिः न स्यात्। कुतो न स्यात्? उपादान निवृत्तिम् अंतरेण उपादेय अनिवृत्तेः। अतः न सत्यम् असत्यस्य उपादानम्। इयमेका युक्तिः। अपरा युक्तिः सत्यस्य अपरिणामित्वाच्च इदं जातं। किंच सत्यम् उपादानं न इति मया केन अभिप्रायेण उच्यते? सत्यं परिणाम्युपादानं न इत्यभिप्रायेण उच्यते। सत्यस्य चैतन्यस्य विवर्तोपादानत्वं तु अस्ति एव तद्विषये चर्चा नास्ति। परिणाम्युपादानकारणम् असत्यस्य सत्यमेव परिणाम्युपादानकारणं भवतु इति न वक्तुं शक्यते। विवर्ताधिष्ठानत्वं तु स्पष्टमेव तत्र अस्माभिः निराकरणं नैव क्रियते इति स्मारयन्ति। विवर्ताधिष्ठानत्वं तु अभ्युपेयते एव।
तथा च किं जातम् उभयत्र अव्याप्तिः परिहृता इतः परम् अन्यत्र अव्याप्तिशङ्का वर्तते तां शङ्काम् अग्रिमे पाठे इत्युक्ते श्वः पश्यामः अधुना चैट बॉक्स मध्ये को अत्र आचार्य कस्मिन् अंशे कस्मिंश्चित् अंशे अज्ञानस्य अभावस्य कस्मिंश्चित् अंशे तु साजात्यम इज रिक्वायर्ड न एवं कस्मिंश्चित् अंशे तो हम्म। सः अंशः कः अज्ञान अनिर्वचनीयत्वं मिथ्यात्वं समानो धर्मः उपादानस्यापि अस्ति उपादेयस्यापि अस्ति तदेव परिभाषायामपि तदेव उक्तं पश्यन्तु तत्र घटाभावभ्रमस्थले अनिर्वचनीयः यः घटाभावो जायते तस्य उपादानं किमिति चर्चा किमर्थं व्यावहारिकः प्रातिभासिकं घटाभावं त्यजन्तु नाम व्यावहारिकः घटात्यन्ताभावो वर्तते तस्य किम् उपादानम् इत्युक्ते माया एव उपादानमिति वक्तव्यं तर्हि तत्र अयं प्रश्नः अनुवर्तते मायायाः भावरूपत्वे व्यावहारिकस्य घटाभावस्य च अभावरूपत्वे कथं तयोरुपादानोपादेय भावः स्यात् इति प्रश्नं कृत्वा समाधानमिदमेव कश्चिदंशः समानो भवेत् खलु तर्हि मायायामपि मिथ्यात्वं वर्तते घटाभावे अपि मिथ्यात्वं वर्तते अनिर्वचनीयत्वं वर्तते अयमंशः समानः भावत्वम् अभावत्वं च विलक्षणं भवतु कोऽपि क्लेशो नास्ति इति तत्र परिभाषायामपि तदेव उत्तरम् अत्रापि तदेव उत्तरम् कश्चिदंशः समानो भवेत् खलु परिणाम्युपादानकारणे यो धर्मः वर्तते सः कश्चित् धर्मः उपादेये अपि भवेत् प्रकृते अज्ञानम् परिणाम्युपादानकारणं तत्र प्रकृते कः घटाभावः उपादेयः कः समानो धर्मः अनिर्वचनीयत्वं मिथ्यात्वम् इति उभयत्र समानो धर्मः वर्तते इति जातम् इदानीं चैट बॉक्स मध्ये सिद्धान्ति मते प्रागभावस्य घटान्योन्याभावस्य घट अज्ञानोपादानकत्वं स्वीक्रियते इदानीम् उक्तरीत्या भावरूपम् अज्ञानं भावाभावविलक्षणम् अज्ञानम् एतेषां सर्वेषाम् उपादानम् इति स्वीकर्तव्यमेव यतो हि मायायाः सकलजगदुपादानत्वं मायां तु प्रकृतिं विद्यादिति श्रुत्या बोधितम् अतः एते घटप्रध्वंसाभावो वा प्रागभावो वा एते सर्वे अपि जगति अन्तर्भवन्ति ब्रह्मभिन्नत्वावच्छिन्नाः इमे सर्वेपि इति कृत्वा मायोपादानकत्वं वर्तते एव तत्र कोऽपि क्लेशो नास्ति तदेव अज्ञानोपादानकाः सन्ति द्वितीये प्रश्नस्यापि इदमेव उत्तरम् अलीकत्वं नापेक्षितम् अज्ञानं तेषाम् उपादानम् इति स्पष्टं ग्रन्थेषु अस्ति एव अनन्तरं तृतीयः प्रश्नः निवर्त्ययोः मध्ये वध्यघातकः तत्र सः अनवस्थानरूपः सम्बन्धः वध्यघातकभावो नास्ति सः अनवस्थानम् इति तत्र सम्बन्धो वर्तते कुतः इत्युक्ते तमः प्रकाशयोः यादृशो विरोधः तादृशः एव ज्ञानाज्ञानयोरपि विरोधः वर्तते चतुर्थः प्रश्नः दीर्घः अद्वैतसिद्धान्ते अस्माभिः तदेव अस्य प्रश्नस्य मया आदौ एव उत्तरम् उक्तं विवरणप्रस्थानानुसारेण तु ज्ञानप्रागभावः अङ्गीक्रियते यैः आचार्यैः ज्ञानप्रागभावो नाङ्गीक्रियते चेदपि कोऽपि दोषो नास्ति यतो हि सः प्रक्रियाभेदः अवश्यम् अस्माभिः अभ्युपगन्तुं शक्यते यया यया भवेत् पुंसां व्युत्पत्तिः प्रत्यगात्मनि सा सैव प्रक्रिया ज्ञेया साध्वी सा च अनवस्थिता इति वार्तिकवचनानुसारेण ज्ञानप्रागभावम् अङ्गीकृत्य या प्रक्रिया प्रवर्तते तया प्रक्रियया यदि तत्त्वम् अवगन्तुं शक्यते तर्हि सा प्रक्रिया अनुसन्धेया ज्ञानप्रागभाव अनङ्गीकारमतम् आश्रित्य यदि तत्त्वम् अवगन्तुं शक्यते तर्हि सा प्रक्रिया अनुसन्धेया इति कोऽपि किन्तु क्लेशो नास्ति इति मम ज्ञान प्राग अभावस्य ज्ञानम् अस्माभिः भवितुं शक्येत वा ज्ञान प्राग अभावस्य ज्ञानं प्रतियोगिपूर्वकम् एव भवति ज्ञान प्राग तर्हि पश्यन्तु तत्र नियमः अस्ति इदं कुत्र आगतम् इत्युक्ते अहं वदामि मया प्रश्नः अवगतः तत्र सोपाधिकत्वभङ्गः इति एकं प्रकरणमस्ति अनन्तरम् आभाससाम्यभङ्गः इति प्रकरणमस्ति अनन्तरं प्रत्यक्षबाधोद्धारः आरभ्यते तत्र सामान्यलक्षणाप्रत्यासक्तिखण्डनम् इति अवान्तरविचारो वर्तते वस्तुतः सामान्यलक्षणाप्रत्यासक्तिः न्यायामृतकाराणां स्वकीयं मतं न तार्किकाणां मतं प्रसङ्गात् खण्डितं वर्तते तत्र अयम् अंशः अस्ति घटप्रागभावो ज्ञातव्यः चेत्
घटोपि ज्ञातव्यः खलु इत्यादि प्रश्नाः सन्ति। तत्र अस्य प्रश्नस्य समाधानमस्ति ज्ञानप्राग्भावः ज्ञातव्यः इत्युक्ते ज्ञानं तत् प्राग् ज्ञातव्यं खलु इत्युक्ते अहं तद् दृष्ट्वा समाधानं वदामि, किन्तु तस्य समाधानम् अस्ति तत्र। तत्र विशिष्टज्ञानस्य विशेषणं विशिष्टज्ञानं प्रति विशेषणज्ञानं कारणम् इति नियमः अस्ति खलु, सः नियमः परिष्कर्तव्यः। विशिष्टज्ञानं प्रति विशेषणज्ञानमिति मास्तु, विशेषणतावच्छेदकप्रकारकज्ञानमस्ति चेत् पर्याप्तं। ज्ञानत्वं गृहीतं चेत् ज्ञानप्रागभावः ग्रहीतुं शक्यते इति तत्र उत्तरम् अस्ति। अहं तद् दृष्ट्वा सम्यक् वदामि श्वः। अत्र अभावविलक्षणत्वम्, अत्र अभावपदस्य तुच्छ एक्स्प्लेनेशन् वयं न कर्तुं शक्नुमः। अभावविलक्षण अभावः तुच्छो न, अस्माकं मते घटाभावः पटाभावः तुच्छो न, यतोहि मायादस्य उपादानं, तुच्छस्य माया उपादानं न। सम्यक्। एवम्। अन्यः कोऽपि प्रश्नः अस्ति वा? मया उच्यमानम् अवगन्तुं शक्यते वा? अथवा वेगेन इव उक्तं वा मया? मन्दं वक्तव्यं वा इतोपि? सम्यक् अस्ति आचार्य, सम्यक् अवगम्यते। तदेव, भवन्तः पुरतः न सन्ति चेत् मया प्राक् सूचितं, कोऽपि पुरतः नास्ति चेत् किञ्चित् वेगेनापि स्यात्। पुरतः सन्ति चेत् भवतां मुखं दृष्ट्वा, मुखे मालिन्यमस्ति चेत् नावगतं, मुखे प्रसन्नता अस्ति चेत् अवगतम् इत्यादि अनुमानं कर्तुं शक्येत। इदानीम् अवगम्यते न वा? आमाम् अवगम्यते। अस्तु, तर्हि समापयामः। आमाचार्य। मायाकल्पितमात्रता मुखमृषाद्वैतप्रपञ्चाश्रयः सत्यज्ञानसुखात्मकश्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।